नमस्ते अस्तु भगवन् विश्वेश्वराय मकादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय देवाय नमः त्रयं भगं यजामगे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृता आत् तत्पुरुषाय वित्मगे मगा देवाय धीमगे तन्नो रुद्रप्रचोदयात् तत्पुरुषाय वित्मगे चक्रदुण्डाय धीमगे तन्नो नन्दिप्रचोदयात् कार्तिकेयाय वित्मगे शक्तिकर्ताय धीमगे तन्नो स्कन्दप्रचोदयात् कालकालाय वित्मगे कालभैरवाय धीमगे तन्नो स्वर्णाकर्षणभैरवप्रचोदयात् श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्कर अपार करुणासिन्धुं ज्ञानतं शान्तरूपिणीं श्रीचन्द्रशेखरं गुरुं प्रणमामि मुतान्वगं वज्रनकाय वित्मगे तीक्ष्णदङ्गुष्ठराय धीमघि तन्नो नारसिंहप्रचोदयात्